नमस्कार मित्राणि, शुभ संध्या। समाजे वयं पश्यामः प्रत्येक कार्यस्य किमपि लक्ष्यम् उद्देश्यं च भवति एव। लक्ष्यं विना मानवस्य जीवनं निरर्थकं भवति। तथैव उद्देश्यम् अपि प्रत्येककार्यस्य किमपि भवति एव। तथैव संस्कृतशिक्षणस्य उद्देश्यं किमस्ति, अद्य तस्मिन् विषये वयं चर्चां कुर्मः एव। ये खलु शिक्षाशास्त्रे प्रवेशपरीक्षार्थं सिद्धतां कुर्वन्ति तेषां कृते तु सत्रमिदम् अत्यन्तं महत्त्वपूर्णं भवति, यतोहि एतस्मात् सन्दर्भात् बहवः प्रश्नाः भवति एव। अद्य वयं चर्चां कुर्मः शिक्षण अभिरुचि इति तृतीय अन्वितेः, इत्युक्ते तृतीय यूनिट्तः शिक्षण अभिरुचि इति तृतीय यूनिट्तः वयं संस्कृतशिक्षणस्य उद्देश्यम् इति विषये चर्चां कुर्मः एव। तर्हि प्रारम्भं कुर्मः एव पश्यामः किमस्ति। विगत दिने वयं संस्कृतशिक्षणस्य सिद्धान्तानां विषये चर्चां कृतवन्तः। अद्य वयं संस्कृतशिक्षणस्य उद्देश्य सम्पर्के चर्चयामः एव। पश्यन्तु, ये खलु शिक्षण अभिरुचि मध्ये 16 बिन्दवः सन्ति एव। शिक्षा सिद्धान्तः, शिक्षण उद्देश्यं, शिक्षकस्य गुणः, शिक्षा उद्देश्यं, पुनश्च अनुशासनं, शिक्षणवृत्ति, कक्षा प्रबन्धनं, शिक्षकभूमिका, तथैव अन्ये अपि विषयाः सन्ति, यथा प्राचीनशिक्षा, गृहकार्यं, शिक्षां प्रति चेतना, शिक्षा आयोगाः, शिक्षा समस्याः, मूल्यशिक्षा, शिक्षा मनोविज्ञानं, शिक्षा इतिहासः। एवं प्रकारेण 16 विषयाः सन्ति। प्रत्येकस्मिन् विषये वयं चर्चां कुर्मः। विगतदिने अस्माकं चर्चा सञ्जाता एव शिक्षा सिद्धान्तानां सम्पर्के। अद्य चर्चां कुर्मः शिक्षण उद्देश्य सम्पर्के एव। भवन्तः एतत् किञ्चित् जानन्तु एव, भारते प्रायः 82,700 भाषाः सन्ति येन जनाः वार्तालापं कुर्वन्ति। अर्थात् भारते 82,700 इत्युक्ते 782 भाषया जनाः वार्तालापं कुर्वन्ति एव। तेषु यदि वयं पश्यामः तेषु 37 ये भाषाः सन्ति अणभारतीयभाषाः सन्ति। पुनश्च पश्यामः चेत् 15 भाषाः सन्ति, या भाषाः लिखितरूपिताः सन्ति, लिखितरूपेण भवन्ति एव। नाम 782 भाषाः सन्ति, तेषु 37 भाषाः सन्ति ये खलु अणभारतीयभाषा इत्युक्ते वैदेशिकभाषाः। पुनश्च 15 भाषाः सन्ति येषां लिपयः सन्ति एव, यथा ओडिया लिपि अस्ति, संस्कृतम् अस्ति, हिन्दी अस्ति। तथैव 15 भाषाणाम् एव किमस्ति, मुख्यतया वयं लिपिं द्रष्टुं पारयामः एव। अग्रे सम्प्रति पश्यामः शिक्षण उद्देश्यं किमस्ति, एकवारं पश्यन्तु एव। शिक्षण उद्देश्यं भवति प्रत्येककार्यस्य किमपि लक्ष्यं भवति एव। सामान्यरूपेण पश्यामः चेत् तथैव शिक्षणस्य किं लक्ष्यमस्ति, न व्यवहारकौशलप्राप्ति। शिक्षणम् इत्युक्ते शिक्षाग्रहणं। वयं पाठं किमर्थं पठामः, वयं महाविद्यालये किमर्थं पठामः, विद्यालये किमर्थं पठितवन्तः, तस्य कारणम् अस्ति व्यावहारिककौशलप्राप्ति। प्रथमं लक्ष्यम् अस्ति किं, व्यावहारिककौशलप्राप्ति। अस्माकं व्यवहारेषु कुशलता आगच्छेत्। यथा भवन्तः द्रष्टुं पारयन्ति, कश्चन अशिक्षितजनः यथा व्यवहारं करोति, यथा भाषाणां प्रयोगं करोति, यथा अन्यैः साकं व्यवहारं करोति, तथा शिक्षितजनः न करोति एव। सामान्यरूपेण वयं द्रष्टुं पारयामः एव, यथा तेषां भाषा भवति, यथा तेषां चिन्तनं भवति, तथा शिक्षितजनानां भाषा न भवति एव। पुनश्च प्रभाव उत्पादकता इत्युक्ते यः जनः यथा शिक्षितः भवति तस्य प्रभावः समाजे तथा भवति एव। यथा भवन्तः द्रष्टुं पारयन्ति, भारतस्य प्रधानमन्त्री महोदयमेव पुस्तकानि यदा कदापि समयः रिक्तः भवति तदा पुस्तकानि पठन्ति एव। तस्य यथा प्रभावः अस्ति समाजे, तथैव अन्येषाम् अस्ति वा। यथा नाम्ना यथा समाजे किं भवति, ये खलु IAS ऑफिसर् भवन्ति, इत्युक्ते जिल्लापाल कलेक्टर् भवति, ते बहु पठित्वा एव कलेक्टर् भवन्ति, IAS भवन्ति। तेषां यथा समाजे प्रभावः भवति, तेषां ज्ञानानुगुणं वयं यथा प्रभाविता भवामः, तथा अन्येषां भवति वा। अन्ये सर्वकारीय उद्योगेषु ये सन्ति तेषां तथा भवति वा। कथनस्य अभिप्रायः भवति, शिक्षणस्य उद्देश्यद्वयं भवति। एकं भवति व्यावहारिककौशलप्राप्ति, अन्यम् एकम् अस्ति प्रभाव उत्पादकता। प्रभाव उत्पादक भवेत्, प्रभावी भवेत्, पुनश्च व्यवहारेषु कौशलप्राप्ति भवेत्। एतद्वयं शिक्षणस्य उद्देश्यं भवति एव। सामान्यरूपेण वदामि, तदर्थमेव शिक्षा अस्माकं चलति एव। उद्देश्यम् इति शब्दस्य एकवारं वयं व्युत्पत्तिं कृत्वा पश्यामः।
उद्देश्य शब्दं यदि पश्यामः अत्र उत् उपसर्गपूर्वकं दिस् धातुः ण्यत् प्रत्यये एव उद्देश्य शब्दस्य एव निष्पन्नं भवति एव। उद्देश्य शब्दस्य निष्पन्न कथं भवति? उत् उपसर्गपूर्वकं दिस् धातुः कर्मणि ण्यत् प्रयोगे उद्देश्य शब्दं सिद्ध्यति एव। यस्य अर्थः किम् अस्ति? दिशा निर्देशकरणम् इति। उद्देश्य इति शब्दस्य अर्थं किं भवति? दिशा निर्देशकरणम् इत्युक्ते यदि भवन्तः संस्कृत शिक्षकः भवितुम् इच्छन्ति तदर्थं किं करोति? उद्देश्यम् एकं मार्गं दर्शयति। दिशा इत्युक्ते मार्गं दर्शयति एव। संस्कृतं पठनार्थं यदि भवतां कृते कश्चन मार्गं यदि कः दर्शयति तद्भवति एव उद्देश्यं। भवतः उद्देश्यं किम, लक्ष्यं किम् अस्ति इत्युक्ते संस्कृतशिक्षकः अहं भविष्यामि। तदर्थम् एकं समुचितं मार्गं कः दर्शयति? उद्देश्यमेव। तदर्थं मध्ये मध्ये किम् आगच्छति? शिक्षाशास्त्रे प्रवेशपरीक्षायाम् उत्तीर्ण भवेत्, तदुपरान्त पुनश्च टेट् परीक्षा उत्तीर्ण भवेत्, सी टेट् भवतु, ओसेस् टेट् भवतु, री टेट् भवतु, एवं प्रकारेण किम् अस्ति? यद् सोपानं भवति तत्र प्रेरयति एव, दिशां दर्शयति, लक्ष्यं प्रति प्रेरयति एव उद्देश्यम्। शिक्षण उद्देश्य विषये यदि पश्यामः, शिक्षण उद्देश्य अंतर्गत त्रयः मुख्यबिन्दवः सन्ति एव। शिक्षण उद्देश्ये कति बिन्दवः सन्ति? त्रयः मुख्यबिन्दवः सन्ति। एकमस्ति दिशा, पुनश्च भवति व्यवस्थित परिवर्तनम्, अनन्तरम् अस्ति क्रिया। एतेषु त्रिषु क्षेत्रेषु एते त्रयाणां विषये एकवारम् अवगच्छामः एव। दिशा इत्युक्ते किं? दिगं दर्शयति। इदानीं भवतः लक्ष्यं किम् अस्ति? उद्देश्यमिति शब्दस्य अर्थं ज्ञातवन्तः खलु? दिशां दर्शयति, लक्ष्यं प्रति प्रेरयति। लक्ष्यं प्रति प्रेरयति तस्मिन् समये किं भवति? प्रारम्भिकसमये दिशां दर्शयति। दिशाम् इत्युक्ते मार्गं दर्शयति। संस्कृतशिक्षकः भवन्तः भविष्यन्ति। तदर्थं दिगं किम् अस्ति? नाम प्रारम्भिकसमये शिक्षाशास्त्रीपरीक्षायाम् उत्तीर्णता भवेत्, अनन्तरं शिक्षाशास्त्री मध्ये पठनीयं, पुनश्च टेट् परीक्षायाम् उत्तीर्ण भवितव्यम्, अनन्तरमेव संस्कृतशिक्षकः कश्चन भवितुम् अर्हति एव। अतः दिशां कः दर्शितवान्? नाम प्रारम्भिकसमये किम् उद्देश्यं किं दर्शितवान्? दिशामेव। परवर्ती समय व्यवस्थित परिवर्तनम्। शिक्षाशास्त्री मध्ये सर्वे विषयाः संस्कृतेन भवन्ति, लेखनीयमपि संस्कृतेन, कक्षा अपि संस्कृतेन भवति। अतः किं करोति? आवश्यक अनुगुणं परिवर्तनं करोति। प्रत्येकविषयस्य सारांशं ज्ञातव्यं भवति, पुनश्च संस्कृतेन सामान्यवार्तालापस्य अपि आवश्यकता अस्ति। अतः सामान्यरूपेण स्वजीवने अपि परिवर्तनमपि कारयति, व्यवस्थित आवश्यकतानुगुणं परिवर्तनं कारयति। अनन्तरं क्रियां करोति इत्युक्ते कार्यं करोति एव। प्रारम्भिकसमये दिशां दर्शयति, आवश्यकतानुगुणं परिवर्तनं कारयति, अन्ते गत्वा स क्रियां करोति। अनन्तरं गत्वा वयं लक्ष्यस्थले एव प्राप्नुमः अथवा लक्ष्यस्थलं वयं प्राप्नुमः एव। अतः उद्देश्यानां निर्धारणसमये विवेकमाध्यमेन एव करणीयं। यदा कदापि वयम् उद्देश्यानां प्रति गच्छामः तस्मिन् समये विवेकमाध्यमेन इत्युक्ते बहु सम्यक् रूपेण विचिन्त्य एव करणीयमेव। संस्कृतशिक्षणस्य उद्देश्यानां निर्धारणसमये त्रयः ध्येयबिन्दवः सन्ति, ध्येयपक्षाः सन्ति। इतः एव मुख्यविषयस्य आरम्भः भवति एव। प्रश्न इतः एव अधिकाधिक आगच्छन्ति एव। अतः इतः एव भवन्तः प्रश्नं तु अवश्यं कदाचित् भविष्यति एव। संस्कृतशिक्षणस्य उद्देश्यानां निर्धारणसमये कति पक्षाः सन्ति अथवा कति बिन्दवः सन्ति इत्युक्ते तत्र भवन्तः त्रयः पक्षाः इति लिखितुं पारयन्ति एव। केचते ज्ञानात्मकपक्षः इत्युक्ते अत्र ज्ञानस्य ग्रहणं भवति, अनन्तरं भावात्मकपक्षः अत्र किं प्रभाव उत्पादनं भवति, पुनश्च अस्ति मनोगत्यात्मकपक्षः इत्युक्ते अत्र प्रेरणाप्राप्तिः भवति एव। अतः एतत् किञ्चित् ध्याने नाम स्थातव्यमेव। संस्कृतशिक्षणस्य उद्देश्यानां निर्धारणसमये कति पक्षाः सन्ति? त्रयः पक्षाः सन्ति इति ज्ञातव्यमेव। परवर्ती अग्रे गच्छामः। ज्ञानात्मक उद्देश्यम् इत्युक्ते किमस्ति एतदपि किञ्चित् ज्ञातव्यमेव। ज्ञानात्मक इत्युक्ते ज्ञानस्य वर्धनम् इति सामान्य अर्थं भवति एव। अतः छात्राणां ज्ञानात्मक उद्देश्यस्य बुद्ध्यार्थं वयं किं कर्तुं पारयामः? पंचतंत्र हितोपदेशं प्रति आग्रह सृष्टि इत्युक्ते ज्ञानं सम्प्रति कुत्र उपलभ्यते? पुस्तकेषु उपलभ्यते। वयं पश्यामः साम्प्रतिककाले छात्राः पुस्तकानि पठितुं न इच्छन्ति एव। सत्यं वदामि, यत्र कुत्र भवन्तः गच्छन्तु छात्राः दूरवाणीं व्यवहर्तुम् इच्छन्ति एव, किन्तु पुस्तकानि पठितुं न इच्छन्ति। अतः यदि ते मातृभाषा पुस्तकं पठितुं न इच्छन्ति, संस्कृतपुस्तकं वा किमर्थं पठिष्यन्ति? अतः तस्मिन् समये तेषु क्षेत्रेषु अस्माकं किं करणीयं? नाम पञ्चतन्त्र पुनश्च हितोपदेश एतादृशा कथा तेषां कृते पठितुं
अवसरस्य प्रकल्पनीयं तेषां कृते ते यथा पठिष्यन्ति तदर्थं तेषां कृते प्रेरणा दातव्या एव तेषां कृते तथैव एते विषय पठनाय आग्रहसृष्टिः करणीया एव पुनश्च अस्ति किं चाणक्यनीतिश्लोक विद्रोनीतिश्लोकान् उक्त्वा सामाजिकमूल्यबोधं प्रति जागृत करणीयं वयं चाणक्यनीतिं जानीमः एव विद्रोनीति जानीमः एव भर्तृहरिशतकमपि जानीमः तादृशानां नीति उपदेशपूर्ण श्लोकान् अपि तेषां कण्ठस्थीकरण कारणीयं पुनश्च तस्य महत्त्वमपि बोधनीयं केवलं तस्य तद् श्लोकं रटनं करोतु एतदिति न तथैव न तस्मिन् स्थाने तस्य मूल्यबोधं जीवने तस्य आवश्यकता कुत्र अस्ति एतदपि तेषां कृते वक्तव्यमेव अतः चाणक्यनीति विद्रोनीति इत्यादि श्लोकम् उक्त्वा सामाजिकमूल्यबोधं प्रति जागृत करणीयमेव परवर्ती समये अस्ति कालिदासादि कवीनां काव्यनाटकानां सम्पर्के सामान्यज्ञानप्रदानम् इतोपि तेषां ज्ञानं कथं वर्धनं भविष्यति पुस्तकं पठन्ति चेत् तेषां ज्ञानवर्धनं भवति एव अतः पञ्चतन्त्रीतोपदेशग्रन्थाः पठिष्यन्ति चाणक्यनीति विद्रोनीति ग्रन्थाः पठिष्यन्ति पुनश्च इतोपि किमस्ति कालिदास तथैव कवीनां काव्यादि नाटकानां सम्पर्के सामान्यं ज्ञानं दद्मः सामान्यं परिचयं कारयामः येन ते भाविनि काले किं करिष्यन्ति अथवा परवर्ती समये तादृशानां नाटकानाम् अथवा पुस्तकानाम् अपि ते अध्ययनं करिष्यन्ति एव अतः ज्ञानात्मक उद्देश्यं किं भवति ज्ञानात्मक इत्युक्ते ज्ञानस्य वर्धनाय छात्राणाम् एतादृशानां कार्याणि कर्तुं वयं पारयामः एव परवर्ती समये अस्ति भावात्मक लक्ष्यं छात्राणां संस्कृतभाषया सर्वांगीण विकासाय प्रेरणा प्रदानं छात्राणां यथा संस्कृतभाषया सर्वांगीण विकास इत्युक्ते अत्र किं किं भवति मुख्यरूपेण श्रवणं भाषणं पठनं लेखनं चतुर्षु कौशलेषु छात्राणां यथा वर्धनं भविष्यति विकासः भविष्यति तदर्थं तेषां कृते प्रेरणा प्रदानं करणीयमेव साहित्य अनुरागम् उत्पादनं संस्कृत साहित्य क्षेत्रे यथा तदर्थं विविधाः श्लोकाः सन्ति विविधानि सुभाषितानि सन्ति बहवः ग्रन्थाः सन्ति तेषु तेषां यथा रुचिः आगमिष्यति तदर्थमपि अस्माकं प्रयासः करणीयमेव पुनश्च अस्ति रामायण महाभारतादि पठित्वा देशप्रेम भावना जागृत करणीया तेषां कृते किं करणीयम् अस्माकं रामायणं पठतु महाभारतं पठतु केवलम् एतद् इतिहासरूपेण न पठतु पुराणरूपेण न पठतु एतेषां ग्रन्थानां पठनं किमर्थं भवतु नाम देशप्रेम भावना जागृत करणीयार्थं तेषां मनसि देशप्रेम भावना सृष्टिनिमित्तम् एव एतादृशानां ग्रन्थानां पठनार्थं वयं प्रेरयामः एव यथा रामायणे रामः पितृसत्यं पालनं कृत्वा एव वनवासं गच्छति एव पितृ आज्ञां पालयित्वा तथैव महाभारते अपि युधिष्ठिरः युद्धं कर्तुं कदापि न इच्छति यतो युद्धेन बहूनां मृत्युः भवति एतद् ज्ञात्वा सः केवलं पञ्चग्रामः इच्छति तथैव सामान्यरूपेण वयं ज्ञातुं पारयामः एव एतादृशानां ग्रन्थानां पठनेन देशप्रेमभावना जागृत्य भवेत् पुनश्च नीतिवाणी पुस्तकानां पठनाय उत्साहप्रदानं पूर्वमेव उक्तवान् एव नीतिवाणी यथा भर्तृहरिशतकं भवतु चाणक्यनीति एतादृशान् ग्रन्थान् पठितुमपि तेषाम् उत्साहवर्धनं कारणीयमेव काव्यनाटकादि पठित्वा रसानुभूतिप्राप्ति काव्यनाटकादि किमर्थं पठामः रसानुभूतिप्राप्तिनिमित्तं तदपि सूचयामः पुनश्च सर्जनात्मकशक्तेः अभिवृद्धेः साकं शास्त्रानुरागी यथा भवेत् भविष्यत् तदर्थमपि प्रयासः करणीयमेव तेषां सर्जनात्मक इत्युक्ते रचनात्मक सर्जनात्मक इत्युक्ते रचनात्मक ज्ञानस्य वृद्धेः साकं ते यथा भाविनि काले किं भविष्यन्ति शास्त्रानुरागी समाजे वयं पश्यामः बहवः छात्राः किं सन्ति +3 पर्यन्तं पठन्ति शिक्षाशास्त्री कुर्वन्ति इदानीम् उद्योगं प्राप्तवन्तः अध्ययने तेषां रुचिः न भवति एव अतः तथा न करणीयमेव तेषां यथा अध्ययने अपि रुचिः भविष्यति ते अग्रे अपि गत्वा यथा कार्यं करिष्यन्ति तदर्थमपि अस्माकं सर्वदा प्रयासः भवेत् एव अनन्तरम् अस्ति मनोगत्यात्मकपक्षे अथवा कौशलात्मक लक्ष्यमिति भिन्नं भिन्नं भवति मनोगत्यात्मक भवति केषुचित् स्थानेषु कौशलात्मक भवति कौशलात्मक लक्ष्यं किम् अस्ति नाम तेषां चतुर्षु कौशलेषु तेषां वृद्धिः भवितव्यमेव स्पष्ट उच्चारणेन सह स्वमनोभावप्रकाशनाय दक्षता प्रदानं स्पष्ट उच्चारणं तत्र आवश्यकम् अस्ति पुनश्च स्वमनोभावं प्रकाशनार्थमपि दक्षतायाः आवश्यकं भवति एव स्वरचितविषयं लेखनेन सह विषयहृदयङ्गम करणीयम् स्वयं यत्किमपि रचितवन्तः तद् लेखनेन सह अथवा स्वयमपि किमपि कविता भवतु अथवा नाटकं भवतु इत्यादि आत्मा स्वयमपि लेखनीयं पुनश्च विषयः अपि हृदयङ्गमः भवेत् तथैव करणीयमेव पठितविषयम् आधृत्य सभाकार्येषु सक्रियता प्रदानं
यत्किमपि वयं पठितवन्तः अथवा यत्किमपि वयं पठितवन्तः छात्रान् कृते पाठितवन्तः ते छात्राः तं विषयं समादृत्य सभाकार्येषु यथा कुत्रचित् भाषणप्रतियोगिता अस्ति कुत्रचित् वाग्वर्धिनी अस्ति तेषु क्षेत्रेषु अपि तेषां सक्रियता भवेत् अतः एतेषु विषयेषु अपि अस्माकं ध्यानं दातव्यमेव। सम्प्रति अग्रे गच्छामः। शिक्षण उद्देश्यानां सम्पर्के त्रयः मुख्यबिन्दवः सन्ति। एतस्य विषये कः स्वस्य मतं प्रकाशयति? बेञ्जामिन् ब्लूम् महोदयः। एतत् इतः एव पुनश्च किञ्चित् मुख्यरूपेण आरम्भः भवति। सामान्य संस्कृत तत्त्व आसीत् संस्कृतशिक्षणस्य उद्देश्यसम्पर्के, इतः उद्देश्यानां सम्पर्के आगच्छति एव शिक्षण उद्देश्यसम्पर्के। शिक्षण उद्देश्यसम्पर्के स्वमतं प्रारम्भिकसमये कः प्रतिपादयति इत्युक्ते बेञ्जामिन् ब्लूम् महोदय। कदा प्रकाशयति? 1956 तमवर्षे। 1956 तमवर्षे पाश्चात्य मनोवैज्ञानिक ब्लूम् थियोरी इति अपि पृच्छन्ति, परीक्षायामपि आगच्छति। ब्लूम् महोदयस्य कति शिक्षण उद्देश्यानि आसन् अथवा हिंदी भाषायां प्रश्न आगच्छति सीटेट मध्ये, अत्यन्तं महत्वपूर्णभागः भवति। ब्लूम् एतस्य पूर्णनाम अस्ति बेञ्जामिन् ब्लूम्। बेञ्जामिन् ब्लूम् महोदय कदा एव शिक्षणोद्देश्यानां सम्पर्के स्वस्य मतं प्रकाशितवान् इत्युक्ते 1956 तमवर्षे। कदा प्रकाशितवान्? 1956 तमवर्षे एव एतस्मिन् विषये स्वस्य मतं प्रकटितवान् एव। कति पक्षाः सन्ति इत्युक्ते उक्तवान्? ज्ञानात्मकपक्षः, भावात्मकपक्षः, मनोगत्यात्मकपक्षः एव। संस्कृतक्षेत्रे एतस्य आवश्यकता किम् अस्ति चर्चितवन्तः। इदानीं सामान्यरूपेण पश्यामः एव। ज्ञानात्मक पक्षे इत्युक्ते किं भवति? कन्जेक्टिव् डोमिन्। भावात्मकपक्षे इत्युक्ते आङ्ग्लभाषायां भवति एफेक्टिव् डोमिन्। पुनश्च मनोगत्यात्मकपक्षे इत्युक्ते भवति साइकोमोटर् डोमिन् इति। इत्युक्ते कथनस्य अभिप्रायः भवति बेञ्जामिन् ब्लूम् महोदयः त्रयः पक्षाः सन्ति इत्युक्ते शिक्षणोद्देश्याय त्रयः पक्षाः सन्ति इति उक्तवान्। एकं भवति ज्ञानात्मक, भावात्मक, मनोगत्यात्मक पक्षे इति। प्रत्येकस्मिन् विषये सामान्यरूपेण अपि वयं चर्चयामः एव। बेञ्जामिन् ब्लूम् महोदयः ज्ञानात्मकपक्षे सूचितवान् अथवा स्वपुस्तकेषु अपि सः वर्गीकरणं कृतवान् कथम् एकः छात्रः ज्ञानं प्राप्स्यति। वयं तु ज्ञानं प्राप्नुमः इत्युक्ते पुस्तकं पठामः चेत् ज्ञानं प्राप्स्यामः एवम् अस्माकं चिन्तनमस्ति। सत्यं तद् नास्ति। सत्यं किं भवति? ज्ञानप्राप्तिनिमित्तमपि कश्चन सोपानम् अस्ति, कञ्चन सोपानम् अस्ति। तं सोपानं यदि वयम् आचरामः तर्हि वयं किं भवितुं शक्नुमः? ज्ञानं प्राप्तुं शक्नुमः एव। तदेव ज्ञानम् आजीवनं स्थिरीकरणं भविष्यति अस्माकं मनसि एव। तदर्थं बेञ्जामिन् ब्लूम् महोदयः ज्ञानात्मक उद्देश्ये षड्वर्गाः सन्ति इति उल्लिखितवान्। एकं किम् अस्ति? प्रारम्भिकसमये ज्ञानं, द्वितीय एकं प्रारम्भिकसमये किं भवति? ज्ञानं, तदुपरान्त आगच्छति बोधः, ज्ञानं, द्वितीय आगच्छति बोधः, तृतीय अस्ति प्रयोगः, चतुर्थे विश्लेषणं, पञ्चमे संश्लेषणं, षष्ठे मूल्याङ्कनम्। एतेषां यदि सम्यक् रूपेण वयम् आचरामः तर्हि वयं किं कर्तुं शक्नुमः? ज्ञानं प्राप्तुं शक्नुमः। अस्माकं ज्ञानात्मक उद्देश्यमपि पूर्तिं भवितुम् अर्हति एव। पश्यन्तु, प्रारम्भिकसमये किम् आवश्यकं? ज्ञानम् आवश्यकं। यथा वयं कक्षामध्ये पाठयामः। कक्षामध्ये पाठनकाले किम् एकं शब्दमस्ति? उपरि। एतं शब्दं वयं पाठयामः, उपरि। इदानीम् उपरि इति शब्दस्य अर्थं छात्राणां कृते तु वयं वदामः अथवा यत्किमपि कुर्मः छात्रस्य आजीवनं मनसि तद् भवति यद् उपरि इति शब्दस्य अर्थं भवति उपरि इति, उपरि भागे। तदर्थं वयं किं किं कर्तुं शक्नुमः? प्रारम्भिकसमये शिक्षकः किं करोति? एकं शब्दं वदति उपरि, अनन्तरं तस्य बोधनं करोति। उपरि भागे एकं वाक्यं वदति, गृहस्य उपरि वानरः अस्ति। प्रथमसोपाने सः ज्ञानं दत्तवान् एव उपरि इति। द्वितीयसोपाने शब्दस्य बोधनं कारितवान्। उपरि इति शब्दस्य अर्थं उपरि भागे। उपरि इति शब्दं व्यवहृत्य एकं वाक्यस्य प्रयोगं करोति। कुत्र करोति? प्रयोग इति स्थाने। स्वयं छात्रम् आह्वयति, आगच्छतु, बहिः आगच्छतु। इदानीं पश्यतु, वृक्षः अस्ति, वृक्षस्य उपरि कः अस्ति? छात्रः वदति वृक्षस्य उपरि पक्षी अस्ति इति, विहङ्गः अस्ति इति। इदानीं तस्य आजीवनं प्रयोगः अभवत् एव, सः स्वयं ज्ञातवान् एव। उपरि इति शब्दस्य अर्थं भवति उपरि भागे। तथापि इतोपि एकं वाक्यं सः प्रयोगे पृच्छति, भवान् इतोपि एकं वाक्यं वदतु। तदा सः किं करोति? उपरि इति शब्दं व्यवहृत्य अन्यम् एकं वाक्यं वदति। यथा मस्तक उपरि केशाः सन्ति। तस्मिन् स्थाने शिक्षकः तस्य परिमार्जनं करोति। वदति न, मस्तक न भवति, मस्तकस्य उपरि इति भवति। इदानीं तत् किं भवति? विश्लेषणं भवति एव। एकवारं पुनश्च स्पष्टतां करोमि। ज्ञानतः विश्लेषणपर्यन्तं ज्ञानमध्ये केवलं शब्दज्ञानं भवति,
बोध इति स्थाने तस्य शब्दस्य अर्थं सः जानाति, ज्ञान इति स्थाने शब्दज्ञानम् अभवत्, बोध इति स्थाने शब्दस्य अर्थबोधः अभवत्, प्रयोग इति स्थाने शब्दस्य प्रयोगः सः करोति, प्रयोगं कृत्वा वाक्यं वदति, विश्लेषणम् इति स्थाने स अशुद्धवाक्यं वदति, तस्य समाधानं शिक्षकः करोति, परवर्ती समये अस्ति संश्लेषणम्। इदानीं सः छात्रः किं करोति, स्वयम् एव मूल्याङ्कनं करोति। किं मूल्याङ्कनं करोति, इदानीं सः कथं वाक्यं वदति, अन्ये छात्रः कथं वाक्यानि वदन्ति। उपरि इति शब्दं व्यवहृत्य कश्चन छात्रः वदति विद्यालयस्य उपरि वानरः अस्ति, विद्यालय वृक्षाणाम् उपरि पत्राणि सन्ति, एवं प्रकारेण अन्य छात्राः वदन्ति, एकवचने वदन्ति, द्विवचने प्रयोगं कृत्वा वदन्ति, बहुवचने प्रयोगं कृत्वा वदन्ति, सः कथं वाक्यं वदति, अतः उभयोः मध्ये सः किं करोति, आकलनं करोति एव। अनन्तरं किमस्ति, मूल्याङ्कनम्। इदानीं सः मूल्याङ्कनं करोति। पूर्वं सः उपरि इति शब्दस्य अर्थं ज्ञातवान् आसीत् वा, इदानीं सः जानाति अथवा न जानाति। तथैव एतत्तु सामान्यरूपेण अहम् उपरि इति शब्दं व्यवहृत्य एकं वाक्यम् उक्तवान्। तथैव यदा वयं शास्त्र अध्ययनं कारयामः तस्मिन् समये सामान्यरूपेण शास्त्रस्य ज्ञानं भवति, अनन्तरं तस्य अर्थं सामान्यरूपेण जानीमः, वाक्येषु प्रयोगं कुर्मः, एवं प्रकारेण जीवनेषु प्रयोगं कुर्मः। अनेन प्रकारेण अस्माकं ज्ञानात्मकक्षेत्रस्य वृद्धिः भवति एव। प्रश्नः आगच्छति, ज्ञानात्मकपक्षस्य कति पक्षाः सन्ति इत्युक्ते 6 पक्षाः सन्ति। केच ते ज्ञानं, बोधः, प्रयोगः, विश्लेषणं, संश्लेषणं, मूल्याङ्कनम्। अन्ते सर्व उत्कृष्ट सोपानं किमस्ति, मूल्याङ्कनमस्ति। प्रारम्भिकसोपानं ज्ञानं। सम्प्रति अग्रे पश्यामः एव ज्ञानात्मकक्षेत्रे कति पक्षाः सन्ति इत्युक्ते 16 सोपानानि सन्ति। प्रारम्भिकसोपानं ज्ञानम्, अन्तिमं मूल्याङ्कनं च। परवर्ती सोपानं भवति, तदा परवर्ती पक्षः भवति भावात्मकपक्षः इति। भावात्मकपक्षे किं भवति, अभिवृद्धि, मूल्य, रुचि, प्रशंसा, एतेषां किं भवति, सम्बन्धः भवति एव। अतः भावात्मकपक्षे अभिवृद्धि भवति, मूल्ये भवति, रुचि भवति। रुचि इत्युक्ते छात्राणां कस्मिन् विषये रुचिः अस्ति तदपि ज्ञातव्यमेव। प्रशंसा एते सर्वे तत्र सन्निहिताः भवन्ति एव। अतः शिक्षकस्य यत् कर्तव्यं भवति, किं भवति, सः भावात्मक उद्देश्यानां छात्राणां भावात्मकपक्षस्य तेषां रुचि कुत्र अस्ति, तेषाम् इच्छा कुत्र भवति, तेषां मनोवृत्तिः कुत्र अस्ति, एतेषां विषये ज्ञात्वा एव पाठनीयमेव। तदर्थमपि भावात्मकपक्षे अपि किम् अस्ति, 6 पक्षाः सन्ति। एकमस्ति ग्रहणं, द्वितीयः अस्ति भावात्मकपक्षे अपि 6 पक्षाः सन्ति। ते च वर्तन्ते ग्रहणम्, अनुक्रिया, सन्तोषः, अनुमूलनं, चिन्तनं, व्यवस्था। पश्यामः एव एतेषां 6 पक्षाणां विषये, 6 सोपानानां विषये। आरम्भिकसमये किमस्ति, ग्रहणम् इति अस्ति एव। इदानीं शिक्षकः कक्षां प्रति गत्वा तत्र वदति यत् वयम् अद्य व्याकरणं पठामः इति। इदानीं छात्रः व्याकरणम् इति शब्दं श्रुत्वा किं चिन्तयति, इदानीं व्याकरणं त्यजन्तु, इदानीं भवन्तः चिन्तयन्तु, शिक्षकः कक्षां प्रति समागत्य अद्य वयं गणितं पठामः इति वदति, तद् विद्यालयछात्राणां चिन्तनं किं भवति। अनन्तरं किम् अस्ति, तेषां कीदृशी प्रतिक्रियां दर्शयन्ति। अनुक्रिया इत्युक्ते प्रतिक्रिया, ग्रहणम् इत्युक्ते विषयस्य ग्रहणम् अभवत्, तदुपरान्तं किम् अस्ति, अनुक्रिया। अनुक्रिया इत्युक्ते प्रतिक्रिया। छात्राः निरसः भवन्ति, अरे व्याकरणं वा कः पठिष्यति, व्याकरणम् इति शब्दं श्रुत्वा एव ते किम् इच्छुकाः न भवन्ति पठनाय। अतः ते अनुक्रियां, प्रतिक्रियां दर्शयन्ति, व्याकरणं न पठामः इति। अनन्तरं शिक्षकस्य तत्र दायित्वं भवति छात्राणां सन्तोषस्य सृष्टिकरणार्थम्। इत्युक्ते छात्राः व्याकरणस्य महत्त्वं बोधयति, वदति यत् भवन्तः यदि व्याकरणं पठन्ति चेत् भवन्तः साहित्यविषये पठितुं शक्नुवन्ति, सम्भाषणे अपि शुद्धता आगमिष्यति, दर्शनशास्त्रादि पठिष्यन्ति। अनन्तरं छात्रः सन्तोषः भवति, अरे व्याकरणं तु अत्यन्तं महान् विषयः अस्ति, अस्माकं पठनीयमेव। अतः सः व्याकरणं पठितुम् अग्रे प्रारम्भं करोति एव। प्रारम्भिकसमये किम् अस्ति, ग्रहणं भवति, विषयग्रहणं, तदुपरान्त अनुक्रिया इत्युक्ते स प्रतिक्रियां दर्शयति। तृतीयसोपाने व्याकरणम् इति विषयं श्रुत्वा सः सन्तोषः भवति एव। परवर्ती समये अस्ति अनुमूलनम्। अनुमूलनम् इत्युक्ते किं भवति, तस्य महत्त्वं स जानाति एव। यथा इदानीं सः व्याकरणम् इति शब्दं श्रुत्वा अग्रे यथा निष्क्रियतां न प्रदर्शयिष्यति, तदर्थमपि सः प्रयासरतः भवति एव, तद्भवति अनुमूलनम्। अनन्तरम् अनुमूलनम् इत्युक्ते निष्ठया, मतलब इत्युक्ते तत्र सः सम्यक् रूपेण अवगच्छति चेत् अग्रे एतस्य परिवर्तनं न करणीयमेव। व्याकरणम् इत्युक्ते सः एकवारं व्याकरणस्य महत्त्वं जानाति, पुनश्च व्याकरणं प्रति
किं स्वस्य अभिरुचिमेव सर्वदा दर्शयति एव। अनन्तरं चिन्तनं करोति, किं किं पठनीयमस्ति, किं च करणीयमस्ति, एतेषु विषयेषु चिन्तनं करणीयमस्ति। अन्ते एव व्यवस्था अस्ति। व्यवस्था इत्युक्ते आवश्यकपरिवर्तनानि, किं किम् आवश्यकं व्याकरणपाठनाय, किं च आवश्यकं, कीदृशानि उपकरणानि आवश्यकम्, एतेषु विषयेषु चिन्तयति एव। कीदृशानि पुस्तकानि मम संगृहीतानि, एतेषु विषयेषु चिन्तयति एव। तथैव यथा ज्ञानात्मकपक्षे षड्पक्षे आसन्, तथैव भावात्मकपक्षे अपि षड्पक्षाः सन्ति। प्रारम्भिकं सोपानं भवति ग्रहणम्, अन्तिमं सोपानं भवति व्यवस्था एव। ग्रहणम्, अनुक्रिया, सन्तोषः, अनुमूलनं, चिन्तनं, व्यवस्था, एवं प्रकारेण षड्पक्षाः सन्ति एव। परवर्ती समय अस्ति मनोगत्यात्मकपक्ष इति। ज्ञानात्मकपक्ष गामकक्रियासु क्षम्यताम्, मनोगत्यात्मकपक्षः गामकक्रियासु शारीरिकक्रियासु च अधिकबलं ददाति। ब्लूम् महोदयानुसारम् एतस्य अपि षड्वर्गाः सन्ति। इत्युक्ते ब्लूम् महोदय त्रयः पक्षाः सन्ति इति प्रारम्भिकसमये वदति। ज्ञानात्मक, भावात्मक, मनोगत्यात्मक, प्रत्येकेषु सोपाने षड् वर्गाः सन्ति इति तस्य मतं भवति एव। केचते प्रारम्भिकसमये अस्ति उद्दीपनं, द्वितीय अस्ति कार्यकरणं, तृतीय भवति नियन्त्रणं, समायोजनं, पुनश्च अस्ति स्वाभाविकरणं, तदुपरान्त अस्ति स्वभावः। एवं प्रकारेण षड्पक्षाः सन्ति इति वदति। किन्तु इतोपि कश्चन नाम कयोः पाश्चात्य मनोवैज्ञानिकानां मतं भवति यत् स्पिन्सन् पुनश्च क्लिवर् एतयोः मतं भवति यत् मनोगत्यात्मकपक्षे पञ्चपक्षाः सन्ति इति। एकं भवति प्रत्यक्षीकरणं, व्यवस्था, निर्देशात्मक अनुक्रिया, कार्यप्रणाली, जटिलप्रक्रिया अनुक्रिया, एवं प्रकारेण पञ्चपक्षाः सन्ति इति तस्य मतं भवति एव। आगच्छन्तु मनोगत्यात्मकपक्षे कति पक्षाः सन्ति एतस्य विषये चर्चयामः एव। मुख्यतः अत्र कति पक्षाः सन्ति, पञ्चपक्षाः सन्ति। ब्लूम् महोदयस्य त्यजामः चेत् प्रत्यक्षीकरणम् इत्युक्ते विषयस्य प्रत्यक्षीकरणं, प्रेजेण्टेशन् तथा भवेत्। अनन्तरं व्यवस्था, तस्य जीवने तस्य आवश्यकता किम् अस्ति तथैव व्यवस्था करणीया। निर्देशात्मक अनुक्रिया, कार्यप्रणाली, अन्ते जटिल प्रत्यक्ष अनुक्रिया। जटिल समस्या आगच्छति चेत् तस्य समाधानं कथं करणीयं तस्मिन् क्षेत्रे अपि ध्यानं दातव्यमेव। एवं प्रकारेण मनोगत्यात्मकपक्षे कति पक्षाः सन्ति, पञ्चपक्षाः सन्ति। ब्लूम् महोदयस्य मतानुसारं षड्पक्षाः सन्ति एव। मित्राणि, एतदेव अद्यतनसत्रम् आसीत् यत्र वयं चर्चां कृतवन्तः संस्कृतशिक्षणस्य उद्देश्यानां सम्पर्के। सम्प्रति केचन परीक्षोपयोगी प्रश्नाः सन्ति, तेषां सम्पर्के आलोचयामः एव। डेस् विना भाषाशिक्षायाः उद्देश्यं पूर्णं न भवति। डेस् विना भाषाशिक्षायाः उद्देश्यं पूर्णं न भवति। लक्ष्यं, ज्ञानं, महत्त्वं, ज्ञानं, संस्कृतं। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। न भाषाशिक्षायाः उद्देश्यं पूर्णं न भवति। लक्ष्यं विना उद्देश्यं पूर्णं न भवति। लक्ष्यं नास्ति चेत् उद्देश्यं न आगच्छति। अतः लक्ष्यं विना भाषाशिक्षा उद्देश्यं पूर्णं न भवति। परवर्ती प्रश्नः अस्ति संस्कृतशिक्षणस्य उद्देश्यानां निर्धारणसमये त्रयः पक्षाः सन्ति। अधस्तनेषु कः उपयुक्तपक्षः। जानीमः वयमेव संस्कृतशिक्षणस्य उद्देश्यानां विषये यदा पठामः तदर्थं तस्मिन् समये त्रयः पक्षाः भवन्ति। एकं भवति ज्ञानात्मक, भावात्मक, मनोगत्यात्मक। एतेषु कः पक्षः नास्ति। एकवारं पुनश्च पश्यन्तु, मनोवैज्ञानिकपक्षः एव अत्र समुचितविकल्पः भवति एव। इति मनोवैज्ञानिकपक्षः अत्र नास्ति, मनोगत्यात्मकपक्षः इति भवति। पुनश्च वदामि कति पक्षाः सन्ति, त्रयः पक्षाः सन्ति। ब्लूम् मतानुसारं त्रयः पक्षाः सन्ति, ज्ञानात्मक, भावात्मक, मनोगत्यात्मक। परवर्ती प्रश्नम् अस्ति शिक्षणस्य कति उद्देश्यानि भवन्ति। त्रयः, चत्वारः, पञ्च, षड्। शिक्षणस्य कति उद्देश्यानि भवन्ति। सम्यक् उत्तरम् अत्र भवति शिक्षणस्य त्रयः उद्देश्यानि भवन्ति। कति उद्देश्यानि, त्रयः। परवर्ती समय अस्ति ब्लूम् महोदयस्य मतानुसारं ज्ञानात्मकपक्षे कति सोपानानि सन्ति। ब्लूम् महोदयस्य मतानुसारं ज्ञानात्मकपक्षे षड्पक्षानि सन्ति। केचते तदपि किञ्चित् ज्ञानं नाम मनसि स्थापनीयं। प्रारम्भिकसमये किमस्ति, ग्रहणम्, अनन्तरं किमस्ति, क्षम्यतां, ज्ञानं। प्रारम्भिकसमये ज्ञानं, द्वितीय भवति बोधनं, बोधः, तृतीय अस्ति प्रयोगः, चतुर्थे विश्लेषणं, पञ्चमे संश्लेषणम्, अन्ते अस्ति मूल्याङ्कनम्। एकवारं पुनश्च वदामि, ब्लूम् महोदयस्य मतानुसारं ज्ञानात्मकपक्षे कति सोपानानि सन्ति, षड् सोपानानि सन्ति। ते च वर्तन्ते ज्ञानं, ग्रहणं, क्षम्यतां, ज्ञानं, पुनश्च ज्ञानात् परं भवति बोधः, बोधात् परं भवति प्रयोगः, विश्लेषण, संश्लेषण, अन्ते अस्ति मूल्याङ्कनम् एव। परवर्ती प्रश्नं प्रति गच्छामः। प्रियङ्का लघुशिशूनां कृते सिंहसस्य कथां श्रावयति अथवा वदति।
अनेन शिशूनां कस्मिन् क्षेत्रे विकासः भविष्यति इति तस्याः किम् उद्देश्यम् अस्ति। नाम एकं सिंहस्य कथं श्रावयति तस्य मुख्यलक्ष्यं किम् अस्ति एव पश्यामः चेत् अत्र समुचितविकल्पः भवति एव ज्ञानात्मक उद्देश्यम् इति। तस्य मुख्य लक्ष्यं किम् अस्ति? ज्ञानात्मक उद्देश्यं। छात्राः पञ्चतन्त्र हितोपदेशकथासु प्रेरितभूता भविष्यन्ति, तदर्थं सः एव सिंहस्य कथां श्रावयति एव। समुचितविकल्पः ज्ञानात्मकः इति। परवर्ती प्रश्नः अस्ति, माधव कक्षा प्रारंभे रामायण उदाहरणानि वदति, स कस्मिन् क्षेत्रे विकासे प्रयत्नशीलः। समुचित विकल्प अत्र भवति भावात्मक लक्ष्यम् इति। तस्य लक्ष्यं किम् अस्ति? छात्राः रामायण महाभारत आदि ग्रन्थेषु पठितुं ते इच्छुकाः भवन्तु, तदेव तस्य लक्ष्यम् अस्ति। अतः समुचित विकल्प भावात्मक लक्ष्यम् इति। परवर्ती प्रश्नः अस्ति, अधस्तनेषु किं भावात्मक कौशलस्य अंशः नास्ति? साहित्य अनुराग उत्पादनं, रामायण महाभारत आदि पाठयित्वा देशप्रेम भावना जागृता करणीया, नीतिवाणी पुस्तकानां पठनाय उत्साह प्रदानं, स्पष्ट उच्चारणेन सह स्वमनोभाव प्रकाशनाय दक्षता प्रदानं। पश्यामः चेत् अत्र समुचित विकल्प भवति एव चतुर्थ विकल्प। यतोहि एतत् किमस्ति किमस्ति कौशलात्मकस्य एव अंशः अस्ति एव। छात्राः कौशलेषु कथं दक्षतां प्राप्स्यन्ति तदेव एतस्य लक्ष्यं भवति एव। परवर्ती प्रश्नः अस्ति, संस्कृत साहित्यस्य कश्चन अंशः मिता सर्वदा कक्षायां सस्वरेण पठति, छात्रानपि पठनाय वदति। एतस्य किम् उद्देश्यं? तस्य किम् उद्देश्यं भवति एव? ज्ञानात्मक, भावात्मक, कौशलात्मक। पश्यामः चेत् अत्र समुचित विकल्पः भवति, तस्य लक्ष्यमस्ति कौशलात्मक। इत्युक्ते सः छात्राणां पठन पुनश्च भाषणकौशलस्य विकासार्थं सः प्रयत्नरतः अस्ति एव। परवर्ती प्रश्नः अस्ति, कदा ब्लूम् महोदयः शैक्षिक उद्देश्यानां विषये स्वमतं दत्तवान्? सम्यक् उत्तरम् अत्र भवति 1956 तमवर्षे बेञ्जामिन् ब्लूम् महोदय एव शैक्षिक उद्देश्यानां विषये स्वमतं प्रकाशयति एव। ज्ञानात्मकपक्षस्य सर्वोत्तमपक्षस्य नाम किमस्ति? अत्र सम्यक् विकल्पः भवति मूल्याङ्कनं। ज्ञानात्मकपक्षस्य सर्वोत्तमपक्षस्य नाम किमस्ति? मूल्याङ्कनम् इति भवति एव। मित्राणि, एतदेव अद्यतनसत्रमासीत्, यत्र वयं चर्चितवन्तः शिक्षण उद्देश्यानां सम्पर्के। पुनश्च मिलामः अग्रिमसत्रे, तत्र इतोपि संस्कृतशिक्षणाभिरुचिविषये चर्चां कुर्मः। तावत्पर्यन्तं विरमामि। जयतु भारतं, वन्दे संस्कृतं, वन्दे मातरम्। धन्यवादः मित्राणि, नमस्कारः।